ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिस्सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु। श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्ताय दुःखक्षयकरो भव। ततो रावणसीतायाः शत्रुकर्षणः इयेष पदमन्वेष्टुं चारणाचरिते पदीं दुष्करं निष्प्रतिद्वन्द्वं चिकीर्षन् कर्मवानरः समुदग्रशिरो ग्रीवो गवां पतिरिवाभवौ अदवैडूर्यवर्णेषु स्याद्वलेषु महाबलः धीरः सलिलकल्पेषु विचचार यथा सुखं द्विजान् वित्रास्यन्ति मानुरसापादपान् हरः मृगाञ्च सुबाहून्निघ्नं प्रवृद्ध इव केसरी नीललोहितमाञ्जिष्टपत्रवर्णैः स्वभावविहितैश्चित्रैर्धातुभिः समलङ्कृतं कामरूपिभिराविष्टमभीक्ष्णं सपरिच्छदैः यक्षकिन्नरगन्धर्वैर्देवकल्पैश्च पन्नगैः सतस्य गिरिवर्यस्य तले नागवरायुते तिष्ठन् कपिवरस्तत्र हृदे नाग इवा बभौ स सूर्याय महेन्द्राय पवनाय स्वयंभुवे भूतेभ्यश्चाञ्जलिं कृत्वा चकार गमने मतिम् अञ्जलिं प्राण्मुखकृत्वा पवनायात्मयोनये ततो विववृदे गन्तुं दक्षिणो दक्षिणान्दिशं प्लवङ्गप्रवरैर्दृष्टप्लवने कृतनिश्चयः ववृदे रामवृद्ध्यब्दं समुद्र इव पर्वसु निष्प्रमाणशरीरः सन्लिलिङ्गयुषुवर्णवम् बाहुभ्यां पीडयामास शरणाभ्यां च पर्वतं स च चालाचलश्चापि मुहूर्तं कपिपीडितः तरूणां पुष्पिताघ्राणां सर्वं पुष्पमसातयत् तेन पादपमुक्तेन पुष्पौघेन सुगन्धिना सर्वतः संवृतः शैलो बभौ पुष्पमयो यथा तेन सोच्चमवीर्येण पीड्यमानः स पर्वतः सलिलं सम्प्रसुस्रावमदं मत्त इव द्विपः पीड्यमानस्तु बलिना महेन्द्रस्तेन पर्वतः रीतिर्निर्वर्तयामास काञ्चनाञ्जनराजतीः मुमोच च शिलाशैलो विशालाः समणशिलाः मध्यमेनार्चिषा जुष्टो धूमराजिरिवानलः गिरिना पीड्यमानेन पीड्यमानानि सर्वतः गुहाविष्टानि भूतानि विनेदुर्विकृतैश्वरैः समः सत्त्वसन्नादशैलपीडानिमित्तजः पृथिवीं पूरयामास दिशश्चोपवनानि च शिरोभिः पृथुभिः सर्पा व्यक्तस्वस्तिकलक्षणैः वमन्तः पावकं घोरं ददं सुर्दशनैः शिलाः तास्तदा सविषैर्दष्टा कुपितैस्तैर्महाशिलाः
जज्ज्वलुपावकोद्दीप्ताभिविदुश्च सहस्रधा यानि चौषधजालानि तस्मिन् जातानि पर्वते विषग्नान्यपि नागानां न शेकुस्यमितुं विषम् विद्यते यङ्गिरिर्भूतैरिति मत्वा तपस्विनः त्रस्ता विद्याधरास्तस्मादुत्पेतुस्त्रिगुणैः सह पानभूमिगतं हित्वा हैममासवभाषणम् पात्राणि च महार्षाणि करकांसहिरण्मयीन् पात्राणि च महार्षाणि करकांसहिरण्मयान् लेह्यानुच्चावचान् भक्ष्यान् मांसानि विविधानि च आर्षभानि च चर्माणि खड्गाञ्च कनकस्सरून् कृतकण्ठगणाः क्षीभां कृतकण्ठगुणाः क्षीभा रक्तमाल्यानुलेपनाः रक्ताक्षा पुष्कराक्षाश्च गगनं प्रतिपेदिरे हारनूपुरकेयूरपारिहार्यधरास्त्रियः विस्मितासस्मितास्तस्तुराकाशे रमणैः सह दर्शयन्तो महाविद्यां विद्याधरमहर्षयः सहितास्तस्तुराकाशे वीक्षां चक्रुश्च पर्वतम् शुश्रुवश्च तदा शब्दमृषीणां भावितात्मनां चारणानां च सिद्धानां स्थितानां विमलेम्बरे एष पर्वतसङ्कासो हनुमान् मारुतात्मजः तितीर्षति महावेगः समुद्रं मकरालयम् रामार्धं वानरार्धं च चिकीर्षन् कर्म दुष्करम् समुद्रस्य परं पापं दुष्प्रापं प्राप्तुमिच्छति इति विद्याधरा श्रुत्वा वशस्तेषां महात्मनां तमप्रमेयं ददृशु पर्वते वानरर्षभम् दुदुवे च सरौमानि सकम्पे चाचलोपमः ननाद सुमहानादं सुमहानिवतो यदः आनुपूर्व्येण वृत्तं च लाङ्गूलं रोमविच्छितम् उत्पतिष्यन् विक्षिक्षेपपक्षिराज इवोरगम् तस्य लाङ्गूलमाविद्धमात्तवेगस्य पृष्ठतः ददृशे गरुडेनेव ह्रियमाणो महोरगः बाहु संस्तभयामास महापरिकसन्निभौ ससाद च कपिकट्यां चरणौ सञ्चुकोच च सहृत्य च भुजौ श्रीमांस्तदैव च शिरोधरां तेजःसत्त्वं तदा वीर्यमाविवेश स वीर्यवान् मार्गमालोकयन् दूरादोर्ध्वं प्रणिहिते क्षणः रुरोधहृदये प्राणानाकाशमवलोकयन् पद्भ्यां दृढमवस्थानं कृत्वा स कपिकुञ्जरः निकुञ्चकर्णौ हनुमान्नुत्पतिष्यन्महाबलः वानरश्रेष्ठ यदं वचनमब्रवीत् यथा राघवनिर्मुक्तः सरस्वशनविक्रमः गच्छेत्तद्गमिष्यामि लङ्कां रावणपालितां न हि द्रक्ष्यामि यदि तां लङ्कायां जनकात्मजाम् अनेनैव हि वेगेन गमिष्यामि सुरालयम् यदि वा त्रिदिवे सीतां न द्रक्ष्याम्यकृतश्रमः बद्ध्वा राक्षसराजान् मानयिष्यामि रावणम् सर्वदा कृतकार्योऽहमेष्यामि सह सीतया आनयिष्यामि वा लङ्कां समुत्पाट्य स रावणाम् एवमुक्त्वा तु हनुमान् वानरोत्तमः उत्पपादात वेगेन वेगवान् विचारयन्
सुपर्णमिव चात्मानं मेने स कपिकुञ्जरः समुत्पतति संस्तिस्तु वेगात्ते नगरोहिणः संवृत्य पिटपान् सर्वान् समुत्पेतुः समन्ततः समत्तको यष्टिबकान् पादपान् पुष्पशालिनः उद्वहन्नूरुवेगेन जगाम विमलेऽम्बरे ऊरुवेगोद्धता वृक्षा मुहूर्तं कपिमन्वयुः प्रस्थितं दीर्घमध्वानं स्वबन्धुमिव बान्धवाः तमूरुवेगोन्मदिताः सालाश्चान्ये नगोत्तमाः अनुजग्मुर्हनुमन्तं सैन्यायव महीपतिं सुपुष्पिताग्रैर्बहुभिः पादपैरन्वितः कपिः हनुमान् पर्वताकारो बभूवाद्भुतदर्शनः सारवन्तोदये वृक्षाण्यमज्जन् लवणाम्बसी भयादिव महेन्द्रस्य पर्वतावरुणालये सनानाकुसुमैकेर्णः कपिः सागरकोरकैः सनानाकुसुमैकेर्णः कपिः साङ्कुरकोरकैः सुशुभे मेघसङ्कसद्योतैरिव पर्वतः विमुक्ताः तस्य वेगेन मुक्त्वा पुष्पाणि ते द्रुमाः अवशीर्यन्तसलिले निवृत्ताः सुहृदो यथा लघुत्वेनोपपन्नं तद्विचित्रं सागरे पतत् द्रुमाणां विविधं पुष्पं कपिवायुसमीरितं ताराचितमिवाकाशं प्रभभौ समहार्णवः पुष्पौघेनानुबद्धेन नानावर्णेन वानरः भवौ मेघ इवाकाशे विद्युद्घनविभूषितः तस्य वेगसमादूतैः पुष्पैस्तोयमदृश्यत ताराभिरभिरामाभिरुदिताभिरिवाम्बरं तस्याम्बरगतौ बाहू ददृशा ते प्रसारितौ पर्वताग्राद्विनिष्क्रान्तौ पञ्चास्याविव पन्नगौ पिबन्निव बभौ श्रीमान् सोर्मिमालं महार्णवं पिपासुरिव साकाशं ददृशे स महाकपिः तस्य विद्युत्प्रभाकारे वायुवार्गानुसारिणः नयने विप्रकाशे ते पर्वतस्ताविवानलौ पिङ्गे पिङ्गाक्षमुख्यस्य बृहति परिमण्डले चक्षुषी सम्प्रकाशे ते चन्द्रसूर्या विवोदितौ मुखन्नासिकया तस्य ताम्रया ताम्रमाभवौ सन्ध्यया समुविस्पृष्टं यदा सूर्यस्य मण्डलं लाङ्गूलं च समाविद्धं प्लवमानस्य शोभते अम्बरे वायुपुत्रस्य शक्रध्वज इवोच्छ्रितः लाङ्गूलचक्रेण महान् शुक्लदंष्टो नीलात्मजः यरोचत महाप्राज्ञः परिवेशीव भास्करः स्निग्धेशेनाभिताम्रेण रराजस महाकपिः महता दारितेनेव गिरिर्गैरिकदातुना तस्य वानरसिंहस्य प्लवमानस्य सागरम् कक्षान्तरगतो वायुर्जीमूत इव गज्यति के यदा निपतन्त्युल्काह्युत्तरान्ताद्विनिसृता दृश्यते सानुबन्धा च तदा स कपिकुञ्जरः पतत्पतङ्गसङ्कासो व्यायतः सुशुभे कपिः प्रवृद्धविवमातङ्गकक्षया बध्यमानया उपरिष्टाच्चरीरेण छायया चावगाढया सागरे मारुताविष्टा नौरिवासीत्तदा कपिः यं यं देशं समुद्रस्य जगाम स महाकपिः
ससतस्योर्वेगेन सोन्माद इव लक्ष्यते सागरस्योर्मिजालानामुरसा शैलवर्ष्मणाम् अविघ्नंस्तु महावेगपुप्लुवे स महाकपिः कपिवातश्च बलवान् मेघवातश्च निःसृतः सागरं भीमनिर्घोषं कम्पयामास तुर्भृशं विकर्षन्नूर्मिजालानि बृहन्ति लवणाम्बसी पुप्लुवे कपिशार्दूलो विकिरन्निवरोदसी मेरुमन्दरसङ्काशानुद्धतान् समहार्णवे अतिक्रामन्महावेगस्तरङ्गान् गणयन्निव तस्य वेगसमुद्धूतं जलं स जलदं तदा अम्बरस्तं विबभ्राज शारदाभ्रमिव ततं तिमिनक्रजुषा कूर्मा दुष्यन्ते विवृतास्तदा विस्त्रापकर्षणेनेव शरीराणि शरीरिणां प्लवमानं समीक्ष्यादभुजङ्गाः सागरालयाः व्योम्नितं कपिशार्दूलं सुपर्ण इति मे निरे 10 योजनविस्तीर्णा 30 योजनमायत छाया वानरसिंहस्य जले चारुतराभवत् श्वेताभ्रगणराजीव वायुपुत्रानुगामिनी तस्य सा सुशुभे छाया वितता लवणाम्बसी सुशुभे स महातेजा महाकायो महाकपिः वायुमार्गे निरालम्बे पक्षवानिव पर्वतः येनासौ याति बलवान् वेगेन कपिकुञ्जरः तेन मार्गेण सहसा द्रोणीकृत इवार्णवः आपाते पक्षिसङ्घानां पक्षिराज इवा बभौ हनुमान् मेघजालानि प्रकर्षन् मारुतो यथा पाण्डुरारुणवर्णानि नीलमाञ्जिष्टकानि च कपिना कृष्यमाणानि महाभ्रानि चकाशिरे प्रविशन्नभ्रजालानि निष्पतञ्च पुनः पुनः प्रच्छन्नश्च प्रकाशश्च चन्द्रमा इव लक्ष्यते प्लवमानं तु तं दृष्ट्वा प्लवङ्गं त्वरितं तदा ववर्षु पुष्पवर्षाणि देवगन्धर्वदानवाः ततापनहितं सूर्यप्लवन्तं वानरोत्तमम् शिशेवे च तदा वायुरामकार्यार्थसिद्धये ऋषयस्तुष्टुवश्चैनं प्लवमानं विहाय स जगुश्च देवगन्धर्वा प्रशंसन्तो महाजसं नागाश्च तुष्टुवर्यक्षा रक्षांसि विबुधाखगाः प्रेक्ष्य सर्वे कपिवरं सहसा विगतक्लमम् तस्मिन् प्लवगशार्दूले प्लवमाने हनुमती यक्ष्वाकुकुलमानाद्दि चिन्तयामास सागरः साहाय्यं वानरेन्द्रस्य यदि नाहं हनुमतः करिष्यामि भविष्यामि सर्ववाच्यो विवक्षताम् अहमिक्ष्वाकुनादेन सगरेण विवर्जितः इक्ष्वाकुशशिवश्चायं नावसीदितुमर्हति तदा यया विधातव्यं विश्रमेत यद्यदा कपिः शेषं च मयि विश्रान्तः सुखेनातिपतिष्यति इति कृत्वा मतिं साध्वीं समुद्रश्चन्नमम्बसीं हिरण्यनाभं मैनाकमुवाच गिरिसत्तमः त्वमिहासुरसङ्घानां पातालतलवासिनां देवराज्ञा गिरिश्रेष्ठपरिगः सन्निवेशितः त्वमेषां जातवीर्याणां पुनरेवोत्पतिष्यताम् पातालस्याप्रमेयस्य द्वारमावृत्य तिष्ठसि तिर्यगोर्ध्वमदश्चैव
शक्तिस्ते शैलवर्धितुं तस्मा सञ्चोदयामि त्वामुत्तिष्ठ गिरिसत्तमां स एष कपिशार्दूलस्त्वामुपर्येति वीर्यवान् हनुमान् रामकार्यार्थं भीमकर्माकमाप्लुतः अस्य साह्यं मया कार्यमिक्ष्वाकुकुलवर्तिनः मम हीक्ष्वाकवपूज्या परं पूज्यतमास्तव कुरु साचिव्यमस्माकं नः कार्यमतिक्रमेतु कर्तव्यमकृतं कार्यं सतां मन्युमुदीरयेतु सलिलादोर्ध्वमुत्तिष्ठ तिष्ठस्त्वेष कपिस्त्वयि अस्माकमतिथिश्चैव पूज्यश्च प्लवतां वरः श्यामीकरमहानाभदेवगन्धर्वसेवितः हनुमान् त्वयि विश्रान्तस्ततः शेषं गमिष्यति काकुत्स्थस्य नृशंस्यञ्च मैथिल्याश्च निविवासनम् श्रमं च प्लवगेन्द्रस्य समीक्ष्योत्तातुमर्हसि हिरण्यनाभो मैनाको निशम्य लवणाम्भसः उत्पपातजलातूर्णं महाद्रुमलतायतः महाद्रुमलतायुतः ससागरजलं भित्त्वा बभूवाभ्युत्थितस्तदा यदा जलधरं भित्त्वा दीप्तरश्मिर्दिवाकरः समाहात्मा मुहूर्तेन पर्वतः सलिलावृतः दर्शयामास शृङ्गानि सागरेण नियोजितः शतकुम्भमयै शृङ्गैः सकिन्नरमहोरगैः आदित्योदयसङ्काशैरालिकद्गिरिवाम्बरं तप्तजाम्बूनदैः शृङ्गैः पर्वतस्य समुत्थितैः आकाशं शस्त्रसङ्काशमभवत् काञ्चनप्रभं जातरूपमयै शृङ्गैर्भ्राजमाणैः स्वयं प्रभैः आदित्यशतसङ्काशसोऽभवद्गिरिसत्तमः तमुत्तमसङ्गेन हनुमान्नग्रतस्थितम् मध्ये लवनतो यस्य विघ्नोऽयमिति निश्चितः सतमुच्छ्रितमत्यब्दं महावेगो महाकपिः उरसा पातयामास जीमूतमिव मारुतः सतदा पातितस्तेन कपिना पर्वतोत्तमः बद्ध्वा तस्य कपेर्वेगं जहर्ष च ननन्द च तमाकाशगतं वीरमाकाशे समुपस्थितः प्रीतो हृष्टमना वाक्यमब्रवीत् पर्वतः कपिं मानुषं धारयन् रूपमात्मनः शिखरे स्थितः दुष्करं कृतवान् कर्म त्वमिदं वानरोत्तमा निपत्य मम शृङ्गेषु विश्रमस्य यदा सुखं राघवस्य कुले जातैरुदितः परिवर्धितः सत्त्वान् रामहिते युक्तं प्रत्यच्चयति सागरः कृते च प्रतिकर्तव्यमेष धर्मः सनातनः सोऽयं तत्प्रतिकाराद्धि त्वत्तः सन्मानमर्हति त्वन्निमित्तमनेनाहं बहुमानात् प्रचोदितः तिष्ठत्वं हरिशार्दूलमयि विश्रम्य गम्यताम् योजनानां शतं चापि कपिरेष समाप्लुतः तव सानुषविश्रान्तस्येषं प्रक्रमतामिति तदिदं गन्धवस्वादु कन्दमूलफलं बहु तदास्वाद्य हरिश्रेष्ठविश्रान्तोऽनुगमिष्यसि अस्माकमपि सम्बद्धः कपिमुक्तत्वयास्ति वै प्रख्यातस्त्रिषु लोकेषु महागुणपरिग्रहः वेगवन्तः प्लवन्तो ये प्लवगा मारुतात्मजा तेषां मुख्यतमं मन्ये त्वामहं कपिकुञ्जरः अतिदिक्
किल पूजार्हः प्राकृतोऽपि विजानत धर्मं जिज्ञासमासेन किं पुनः त्वादृशो महान् त्वं हि देववरिष्ठस्य मारुतस्य महात्मनः पुत्रस्तस्यैव वेगेन सदृशः कपिकुञ्जरा पूजिते त्वयि धर्मज्ञपूजां प्राप्नोति मारुतः तस्मात् त्वं पूजनीयो मे शृणु चाप्यत्र कारणम् पूर्वं कृतयुगे तात पर्वता पक्षिणो भवन् ते विजग्मुर्दिशः सर्वा गरुडानिलवेगिनः ततस्तेषु प्रयातेषु देवसङ्गा सहर्षिभिः भूतानि च भयं जग्मुस्तेषां पतनशङ्कया ततः क्रुद्धः सहस्राक्षः पर्वतानां शतक्रतुः पक्रां चिच्छेदवज्रेण तत्र तत्र सहस्रशः समामुपागतः क्रुद्धो वज्रमुद्यम्य देवराट् ततोऽहं सहसा क्षिप्तश्वसनेन महात्मना अस्मिन् लवनतो ये च प्रक्षिप्तप्लवगोत्तमा गुप्तपक्षसमग्रश्च तव पित्राभिरक्षितः ततोऽहं मानयामि त्वां मान्यो हि मम मारुतः पक्षां चिच्छेदवज्रेण तत्र तत्र सहस्रशः समामुपागतः क्रुद्धो वज्रमुद्यम्य देवरातुम् ततोऽहं सहसा क्षिप्तश्वसनेन महात्मना अस्मिन् लवनतो ये च प्रक्षिप्तप्लवगोत्तमा गुप्तपक्षसमग्रश्च तव पित्राभिरक्षितः ततोऽहं मानयामि त्वां मान्यो हि मम मारुतः त्वया मे ह्येष सम्बद्धः कपिमुख्यमहागुणः अस्मिन्नेवं गते कार्ये सागरस्य ममैव च प्रीतिं प्रीतमना कर्तुं त्वमर्हसि महाकपे श्रमं मोक्षाय पूजां च गृहाण कपिसत्तमां प्रीतिं च बहुमन्यस्व प्रीतोऽस्मि तव दर्शनात् एवमुक्तः कपिश्रेष्ठ तन्नगोत्तममब्रवीत् प्रीतोऽस्मि कृतमातिथ्यं मन्युरेषोपनीयतां त्वरते कार्यकालो मे अहश्चाप्यतिवर्तते प्रतिज्ञा च मया दत्ता नस्तातव्यमिहान्तरे इत्युक्त्वा पालिना शैलमालभ्य हरिपुङ्गवः जगामाकाशमाविश्य वीर्यवान् प्रहसन्निव सपर्वतसमुद्राभ्यां बहुमानादवेक्षितः पूजितश्चोपपन्नाभिराशीर्बीरनिलात्मजः अदोर्धं दूरमुत्प्लुत्य सित्वा शैलमहार्णवौ पितुः पन्तानमास्ताय जगाम विमलेऽम्बरे भूयश्चोर्ध्वगतिं प्राप्य गिरिं तमवलोकयन् वायुसूनुर्निरालम्बे जगाम विमलेऽम्बरे तद्वितीयं हनुमतो दृष्ट्वा कर्मसु दुष्करं प्रशशंसुसुराः सर्वे सिद्धाश्च परमर्षयः देवताश्चाभवन् हृष्टास्तत्रस्तास्तस्य कर्मणां काञ्चनस्य सुनाभस्य सहस्राक्लक्षवासवः उवाच वचनं धीमान् परितोषाः स गद्गदं सुनाभं पर्वतश्रेष्ठं स्वयमेव शशीपतिः हिरण्यनाभशैलेन्द्रपरितुष्टोऽस्मि ते भृशम् अभयं ते प्रयच्छामि तिष्ठ सौम्य यदा सुखं साह्यं कृतं ते सुमहद्विक्रान्तस्य हनूमतः क्रमतो योजनशतं निर्भयस्य भये सति
रामस्यैष हि दूत्येन याति दाशरथेर्हरिः सत्क्रियां कुर्वता तस्य तोषितोऽस्मि दृढं त्वया ततः प्रहर्षमगमद्विपुलं पर्वतोत्तमः देवतानां पतिं दृष्ट्वा परितुष्टं शतक्रतुं स वै दत्तवरः शैलो बभूवावस्थितस्तदा हनूमां च मुहूर्तेन व्यतिचक्रामसागरम् ततो देवाः स गन्धर्वाः सिद्धाश्च परमर्षयः अब्रुवः सूर्यसङ्काशां सुरसान्नागमातरम् अयं वातात्मजः श्रीमान् प्लवते सागरोपरि हनुमान्नाम तस्यत्तं मुहूर्तं विघ्नमाचर राक्षसं रूपमास्ताय सुघोरं पर्वतोपमं दंष्ट्राकरालं पिङ्गाक्षं वक्त्रं कृत्वा नभस्समं बलमिच्छामहे ज्ञातुं भूयश्चास्य पराक्रमं त्वां विजेष्यत्यपायेन विषादं वा गमिष्यति एवमुक्ता तु सा दैवी दैवतैरभिसंस्कृता समुद्रमध्ये सुरसा बिभ्रती राक्षसं वपुः विकृतं च विरूपं च सर्वस्य च भयावहं प्लवमानं हनूमन्तमावृत्येदमुवावचः मम भक्षप्रदिष्टस्त्वमीश्वरैर्वानरर्षभ अहं त्वा भक्षयिष्यामि प्रविषेदं ममाननम् एवमुक्तः सुरसया प्राञ्जलिर्वानरर्षभः प्रवृष्टवदनः श्रीमानिदं वचनमब्रवीत् रामो दाशरथिर्नाम प्रविष्टो दण्डकावनं लक्ष्मणेन सह भ्रात्रा वैदेह्या चापि भार्यया अन्यकार्यविषक्तस्य बद्धवैर्यस्य राक्षसैः तस्य सीता हृता भार्या रावणेन यशस्विनी तस्या सकाशं दूतोऽहं गमिष्ये रामशासनात् कर्तुमर्हसि रामस्य साह्यं विषयवासिनी अथवा मैथिलीं दृष्ट्वा रामं चाक्लिष्टकारिणम् आगमिष्यामि ते वक्त्रं सत्यं प्रतिशृणोमि ते एवमुक्ता हनुमता सुरसा कामरूपिणी अब्रवीन्नातिवत्नेनां कश्चिदेषवरो मम दीर्घजिह्वं सुरसया सुघोरं नरकोपमं ससंक्षिप्यात्मनः कायं जीमूत इव मारुतिः तस्मिन् मुहूर्ते हनुमान् बभूवाङ्गुष्ठमात्रकः सोऽभिपत्यासु तद्वक्त्रं निष्पत्य च महाजवः अन्तरिक्षे स्थितः श्रीमान्निदं वचनमब्रवीत् प्रविष्टोऽस्मि हि ते वक्त्रं दाक्षायणि नमोऽस्तु ते गमिष्ये यत्र वैदेही सत्यश्चासीद्वरस्तव तं दृष्ट्वा वदनान्मुक्तं चन्द्रं राहुमुखादिव अब्रवीत् सुरसा देवी स्वेन रूपेण वानरम् अर्धसिद्ध्यै हरिश्रेष्ठ गच्छ सौम्य यथा सुखं समानयस्व वैदेहीं राघवेण महात्मना तत्तृतीयं हनुमतो दृष्ट्वा कर्मसु दुष्करं साधु साध्विति भूतानि प्रशंसुमस्तदा हरिं ससागरमनादृश्यमभ्येत्य वरुणालयं जगामाकाशमाविश्य वेगेन गरुडोपमः सेविते वारिदाराभिपतगैश्च निवेशिते चरिते कैशिकाचार्यैरैरावत निवेशिते
सिंहकुञ्जरशार्दूलपतगोरगवाहनैः विमानैः सम्पतद्भिश्च विमलैः समलङ्कृते वज्रासन्निसमाघातैः पावकैरुपशोभिते कृतपुण्यैर्महाभागैः स्वर्गजिद्भिरलङ्कृते वहता हव्यमत्यर्धं सेविते चित्रभानुना ग्रहनक्षत्रचन्द्रार्कतारागणविभूषिते महर्षिगणगन्धर्वनागयक्षसमाकुले विविक्ते विमले विश्वे विश्वावसुनिवेशिते विश्वावसुनिषेविते देवराजगजाक्रान्ते चन्द्रसूर्ये पथे शिवे विताने जीवलोकस्य वितते ब्रह्मनिर्मिते बहुशः सेविते वीरैर्विद्याधरगणैर्वरैः जगामवायुमार्गे तु गरुत्मानिव मारुतिः प्रदृश्यमानः सर्वत्र हनुमान् मारुतात्मजः बेजेम्बरं निरालम्बं लम्बपक्ष इवाद्रिराट् प्लवमानं तु तं दृष्ट्वा सिंहिका नाम राक्षसी मनसा चिन्तयामास प्रवृद्धा कामरूपिणी अद्य दीर्घस्य कालस्य भविष्याम्यहमासिता इदं हि मे महत्सत्यम् इदं हि मे महत्सत्त्वं शिरस्य वशमागतम् इति सञ्चित्य मनसा छायामस्य समाक्षिपत् छायायां गृह्यमानायां चिन्तयामास वानरः समाक्षिप्तोऽस्मि सहसा पङ्गुकृतपराक्रमः प्रतिलोमेन वातेन महानौ सागरे तिर्यगोर्धमदश्चैव वीक्षमाणस्ततः कपिः ददर्श स महत्पत्यमुत्थितं लवणाम्भसि तद्दृष्ट्वा चिन्तयामास मारुतिर्विकृताननं कपिराजेन कथितं सत्त्वमद्भुतदर्शनम् छायाग्राहि महावीर्यं तदिदं नात्र संशयः सतां बद्ध्वार्धतत्त्वेन सिंहिकां मतिमान् कपिः व्यवर्धत महाकाय प्राहृषीव बलाहकः तस्य सा कायमुद्वीक्ष्य वर्धमानं महाकपेः वक्त्रं प्रसारयामास पातालान्तरसन्निभम् घनराजीव गद्यन्ति वानरं समिविद्रवत् सददर्श ततस्तस्या विवृतं सुमहन्मुखं कायमात्रं च मेधावी मर्माणि च महाकपिः स तस्या विवृते वक्त्रे वज्रसंहननः कपिः संक्षिप्य मुहुरात्मानं निष्पपात महाबलः आस्ये तस्या निमज्जन्तं ददृशस्सिद्धशारिणाः ग्रस्यमानं यदा चन्द्रं पूर्वं पर्वणि राहुना ततस्तस्या नखैस्तेक्षैर्मर्माण्युत्कृत्य वानरः उत्पपादात वेगेन मनः सम्पात विक्रमः तां तु दृष्ट्वा च दृष्ट्या च दाक्षिण्येन निपात्य हि स कपिप्रवरो वेगात् ववृधे पुनरात्मवान् हृतहृत्सा हनुमता पपात विदुराम्भसि स्वयंभुवेव हनुमान् सृष्टस्तस्या निपातने तां हतां वानरेणासु पतितां वीक्ष्य सिंहिकां भूतान्याकाशचारिणी तमूचु प्लवगोत्तमम् भीममध्यकृतं कर्म महत्सत्तं त्वया हतं सादयाद्दमभिप्रेतमरिष्ट
दृष्टं प्लवताम्बर यस्य त्वेतानि चत्वानि वानरेन्द्र यथा तव दुर्यदृष्टिर्मतिर्दाक्ष्यं सकर्मसु सदीं सकर्मसु न सीदतीं सतैः सम्भावितपोजप्रतिपन्नप्रयोजनः जगामाकाशमाविश्य पन्नगासनवत्कपिः प्राप्तभूयिष्ठपारस्तु सर्वतः प्रतिलोकयन् योजनानां शतस्यान्ते वनराजन् ददर्श सः ददर्श च पतन्नेव विविधद्रुमभूषितं द्वीपं शाखामृगश्रेष्ठो मलयोपवनानि च सागरं सागरानूपं सागरानूपजान्द्रुमानं सागरस्य च पत्नीनां मुखान्यपि विलोकयन् समहामेघसङ्कासं समीक्ष्यात्मानमात्मवान् निरुन्धत्तमिहाकाशं चकारमतिमान्मतिं कायवृद्धिं प्रवेगं च मम दष्टैव राक्षसाः मयि कौतूहलं कुर्युरिति मेने कविमहाकपिः मयि कौतूहलं कुर्युरिति मेने महाकपिः ततः शरीरं संक्षिप्य तन्महीधरसन्निभं पुनः प्रकृतिमापेदे वीतमोहयुवात्मवान् तद्रूपमति संक्षिप्य हनुमान् प्रकृतौ स्थितः त्रीन् क्रमानिव विक्रम्य बलिवीर्यहरो हरिः सचारुनानाविधरूपधारी परं समासाद्य समुद्रतीरं परैरशक्य प्रतिपन्नरूपः समीक्षितात्मा समिवेक्षितार्धः ततः सलम्बस्य गिरे समृद्धे विचित्रकूटे निपपातकूटे सकेतकोद्दालकनारिकेले महाद्रिकूटप्रतिमो महात्मा ततस्तु सम्प्राप्य समुद्रतीरं समीक्ष्य लङ्कां गिरिवर्यमूर्ध्नीं कपिस्तु तस्मिन् निपपातपर्वते विधूय रूपं व्यदयन् मृगद्विजान् ससागरं दानवपन्नगायुतं बलेन विक्रम्य महोर्निमालिनं निपत्य तीरे च महोददेस्तदा ददर्श लङ्काममरावतीमिव ससागरं दानवपन्नगायुतं बलेन विक्रम्य महोर्निमालिनं निपत्य तीरे च महोददेस्तदा ददर्श लङ्काममरावतीमिव इत्यर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे प्रथमसर्गः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् त्वमस्मिन् कार्यनिर्योगे प्रमाणं हरिसत्तमाम् हनुमन्यत्नमास्ताय दुःखक्षयकरो भव।